द्वितीये प्रहरं रक्षे दुष्टदैत्यविनाशकः। तृतीये पातु मां शूरो लङ्कादाहवशोभितः। चतुर्थे प्रहरं रक्षेत् पञ्चवक्त्रो महाकपिः। वज्रदेहः कपिश्रेष्ठः शङ्खचक्रगदाधरः रक्षतु मां सदा भक्तं सर्वत्र विजयप्रदः। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकञ्जलिः। पञ्चवक्त्रो हनुमानस्तत्र मे सन्निधिं कुरु। स्तोत्रं पञ्चमुखेन्द्रस्य भक्त्या यः पठते नरः सर्वान् कामानवाप्नोति राम भक्ति प्रदीपितः प्रदीपितः। ॐ नमो हनुमते रुद्रावताराय महाबलाय पञ्चमुखिने कपिश्रेष्ठाय सर्वदुःखनिवारिणे। पूर्वे मुखं कपीन्द्रस्य पातु मां सर्वसिद्धिदम्। दक्षिणे नरसिंहं च सर्वशत्रुनिवारणम्। पश्चिमे गरुडं पातु सर्वविषभयापहम्। उत्तरं वराहं चैव सर्वसम्पत्प्रदायकम्। ऊर्ध्वं हयग्रीवं मे पातु विद्यासिद्धिप्रदं सदा। एवं पञ्चमुखो वीरः सर्वतः पातु मां हनुः। अञ्जनासूनवे तुभ्यं रामदूताय ते नमः। भक्तानुग्रहकर्त्रे च पञ्चवक्त्राय ते नमः। प्रथम प्रहरे पातु राम भक्तो महाबलः। द्वितीये प्रहरं रक्षे दुष्टदैत्यविनाशकः। तृतीये पातु मां शूरो लङ्कादाहवशोभितः। चतुर्थे प्रहरं रक्षेत् पञ्चवक्त्रो महाकपिः। वज्रदेहः कपिश्रेष्ठः शङ्खचक्रगदाधरः रक्षतु मां सदा भक्तं सर्वत्र विजयप्रदः। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकञ्जलिः। पञ्चवक्त्रो हनुमानस्तत्र मे सन्निधिं कुरु। स्तोत्रं पञ्चमुखेन्द्रस्य भक्त्या यः पठते नरः सर्वान् कामानवाप्नोति राम भक्ति प्रदीपितः प्रदीपितः। ॐ नमो हनुमते रुद्रावताराय महाबलाय पञ्चमुखिने कपिश्रेष्ठाय सर्वदुःखनिवारिणे। पूर्वे मुखं कपीन्द्रस्य पातु मां सर्वसिद्धिदम्। दक्षिणे नरसिंहं च सर्वशत्रुनिवारणम्। पश्चिमे गरुडं पातु सर्वविषभयापहम्। उत्तरं वराहं चैव सर्वसम्पत्प्रदायकम्। ऊर्ध्वं हयग्रीवं मे पातु विद्यासिद्धिप्रदं सदा। एवं पञ्चमुखो वीरः सर्वतः पातु मां हनुः। अञ्जनासूनवे तुभ्यं रामदूताय ते नमः। भक्तानुग्रहकर्त्रे च पञ्चवक्त्राय ते नमः। प्रथम प्रहरे पातु राम भक्तो महाबलः। द्वितीये प्रहरं रक्षे दुष्टदैत्यविनाशकः। तृतीये पातु मां शूरो लङ्कादाहवशोभितः। चतुर्थे प्रहरं रक्षेत् पञ्चवक्त्रो महाकपिः। वज्रदेहः कपिश्रेष्ठः शङ्खचक्रगदाधरः रक्षतु मां सदा भक्तं सर्वत्र विजयप्रदः। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकञ्जलिः। पञ्चवक्त्रो हनुमानस्तत्र मे सन्निधिं कुरु। स्तोत्रं पञ्चमुखेन्द्रस्य भक्त्या यः पठते नरः सर्वान् कामानवाप्नोति राम भक्ति प्रदीपितः प्रदीपितः। ॐ नमो हनुमते रुद्रावताराय महाबलाय पञ्चमुखिने कपिश्रेष्ठाय सर्वदुःखनिवारिणे। पूर्वे मुखं कपीन्द्रस्य पातु मां सर्वसिद्धिदम्। दक्षिणे नरसिंहं च सर्वशत्रुनिवारणम्। पश्चिमे गरुडं पातु सर्वविषभयापहम्। उत्तरं वराहं चैव सर्वसम्पत्प्रदायकम्। ऊर्ध्वं हयग्रीवं मे पातु विद्यासिद्धिप्रदं सदा। एवं पञ्चमुखो वीरः सर्वतः पातु मां हनुः। अञ्जनासूनवे तुभ्यं रामदूताय ते नमः। भक्तानुग्रहकर्त्रे च पञ्चवक्त्राय ते नमः। प्रथम प्रहरे पातु राम भक्तो महाबलः। द्वितीये प्रहरं रक्षे दुष्टदैत्यविनाशकः। तृतीये पातु मां शूरो लङ्कादाहवशोभितः। चतुर्थे प्रहरं रक्षेत् पञ्चवक्त्रो महाकपिः। वज्रदेहः कपिश्रेष्ठः शङ्ख। गदाधरः रक्षतु मां सदा।